ओम ओम श्री गुरुभ्यो नमः। नमः सदसे शारीरकमीमांसा शास्त्रे चतुर्थाध्याये प्रथमे पादे द्वितीयमिदम् अधिकरणम् आत्मत्वोपासनाधिकरणम्। आत्मेति तु उपगच्छन्ति ग्राहयन्ति च इति एकसूत्रघटितमिदम् अधिकरणम्। इतः पूर्वम् आवृत्त्यधिकरणे यथा तण्डुलनिष्पत्तिपर्यन्तम् अवगाहादि कर्तव्यं तथा अनुभवजन्यज्ञानपर्यन्तं श्रवणमनननिदिध्यासनानि कर्तव्यानि इति निर्धारितम्। निदिध्यासनकाले यः परमात्मा अवगन्तव्यः सः अहम् इति एव ग्रहीतव्यः उत मम अन्यः मम ईश्वरः परमात्मा इति ग्रहीतव्यः इति अत्र विचारः। यद्यपि प्रमिताधिकरणे अंगुष्टमात्रः पुरुषः ज्योतिरिव अधूमुखः इत्यत्रैव अंगुष्टमात्रः पुरुषः जीवः परमात्मा एव इति निरूपितः। तथापि अत्र संशयकारणं किम् इत्यत्र शास्त्रादेव यः आत्मा अपहतवात्मा विजरो विमृत्यो विचिकित्सः सत्यकामः सत्यसंकल्पः यः सर्वज्ञः सर्ववित् इत्यादि अपहतपाप्मत्वादि गुणाः दृश्यन्ते। संसारिणस्तु जीवस्य तु पुण्यपाप विशिष्टः सुख दुःख जरा मृत्यु रोग विशिष्टः अल्पज्ञः अल्पशक्तिकः इति प्रत्यक्षेन दृश्यते। इति जीवस्य गुणाः प्रत्यक्षमेव। विरुद्धधर्मत्वम् आत्मनि न संगच्छ ऐक्यः न संगच्छते एव इति अत्र पूर्वपक्षः। ऐक्य असंभवे यथा शालग्रामे विष्णुदर्शनवत् प्रतीकदर्शनं कर्तव्यम् इति अत्र पूर्वपक्षः। अपि च यदि ऐक्यं वक्तव्यं जीवस्य ईश्वरत्वं वा वक्तव्यम् उत ईश्वरस्य जीवत्वं वा वक्तव्यम्। यदि जीवस्य ईश्वरात्मत्वम् उच्येत तदा अधिकारी अभावप्रसंगात् शास्त्रानर्थक्यं संभवति। ईश्वरस्य जीवात्मत्वं यदि उच्येत ईश्वर अभावप्रसंगः तथापि शास्त्रानर्थक्यं भवत्येव इति। तस्मात् निदिध्यासनकाले मम अन्यः मम ईश्वरः परमात्मा इति ग्रहीतव्यः। यथा मनोब्रह्मेत्युपासीत इति प्रतीकदर्शनवत् शास्त्रात् ऐक्य आरोपणं कर्तव्यम् इति अत्र पूर्वपक्षः। एवं प्राप्ते अत्र सिद्धान्तः आत्मेति तु उपगच्छन्ति ग्राहयन्ति च इति। यः परमात्मा ज्ञातव्यः सः आत्मा इति प्रत्यगात्मा इत्येव ग्रहीतव्यः। कुतः उपगच्छन्ति ग्राहयन्ति च इति। अत्र
परमेश्वरप्रक्रियायां जबालाः त्वं वा अहमस्मि भगवो देवते अहं वै त्वमसि भगवो देवते इति पठिताः। अहं वै त्वमसि भगवो देवते इति। अहं ब्रह्मास्मि इत्यादि बहवः उपदेशाः श्रूयन्ते इति। ग्राहयन्ति च। एष ते आत्मा सर्वान्तरः एष ते आत्मा अन्तर्यामि अमृतः तत्सत्यं स आत्मा तत्त्वमसि इत्यादि बहुषु श्रुतिषु परमेश्वरं जीवात्मत्वेनैव ग्राहयन्ति। यदुक्तं शालग्रामे विष्णुदर्शनवत् प्रतीकोपासनं कर्तव्यम् इति पूर्वपक्षिणा तत्र उच्यते अत्र वाक्यवैरूपः दृश्यते। यत्र प्रतीकोपासनम् इष्यते श्रुतिना मनोब्रह्मेत्युपासीत आदित्यो ब्रह्मेत्यादेशः इत्यादि स्थलेषु सकृदेव वचनं श्रूयते। अत्र तावत् त्वं वा अहमस्मि भगवो देवते अहं वा त्वमसि भगवो देवते इति उभयदा वचनं दृश्यते। तच्च ऐक्ये एव सम्भवति। तस्मात् वाक्यवैरूप्यात् न प्रतीकदर्शनम् इदम् इति। अपि च भेद निन्दाश्रुतयः अपि वर्तन्ते। मृत्योस्य मृत्युमाप्नोति य इह नानेव पश्यति अत यो अन्यां देवताम् उपास्ते अन्योऽसौ अन्योऽहमस्मि इति न स वेद इत्यादि बह्वयः श्रुतयः विद्यन्ते। भेद निन्दा क्रियते तच्च गौणपक्षे न संगच्छत्येव। तस्मात् न प्रतीकोपासनमिदम्। यदुक्तं विरुद्धधर्मवत्वात् ऐक्यं न सम्भवत्येव इति पूर्वपक्षिणा उक्तं। तत्र उच्यते शास्त्रस्तावत् जीवस्य संसारित्वम् ईश्वरस्य ईश्वरत्वम् अपोह्य ऐक्यं प्रतिपादयति। गुणानां मिथ्यात्वात् नायं दोषः इति। यदुक्तं ईश्वरस्य जीवात्मत्वे ईश्वर अभावप्रसङ्गः इति यत् पूर्वपक्षेण उक्तं तत्प्रत्युच्यते शास्त्रस्तावत् जीवस्य संसारित्व अपोह्य परमात्मनोः ऐक्यम् उपदिशति। शास्त्रादेव ईश्वरसद्भावः अवगम्यते। तस्मात् तत्र न दोषः वर्तते। यदुक्तं यदि जीवस्य परमात्मत्वम् उच्येत अधिकारी अभावप्रसङ्गः इति तत्प्रत्युच्यते ज्ञानात् पूर्वं संसारित्वं तावत् अभ्युपगमात् शास्त्रस्य अर्थवत्वं ज्ञानात् ऊर्ध्वं
यत्र त्वस्य सर्वम् आत्मैवाभूत् तत् केनकं पश्येत् केनकं विजानीयात् यत्र वेद अवेधा भवन्ति इति प्रत्यक्षादि अभावं शास्त्रस्य अभावं च इष्यते एव। तस्मात् तदपि न दोषाय। अत्र पुनः संशयः, यदि जीवस्य परमात्मत्वम् उच्येत कस्य संसारित्वम् इति। अत्र उच्यते यः येन पृच्छ्यते, यः मन्यते अहं संसारी इति, तस्यैव इति। तस्मात् अविद्यामूलकत्वं प्रदर्शितं शास्त्र भाष्यकारैः। तस्मात् परमात्मा अहम् इत्येव ग्रहीतव्यः इति सिद्धान्तपक्षः। निदिध्यासनकाले परमात्मा अहम् इत्येव ध्यातव्ये सति फलं भविष्यति इति कृत्वा फलाध्यायसङ्गतिः। परमात्मावगमे आवृत्ति सिद्ध आवृत्ति उपजीव्य अत्र निदिध्यासनकाले कथं निदिध्यासनं कर्तव्यम् इति अत्र विचार्यते इति कृत्वा पूर्वाधिकरणेन अस्य अधिकरणस्य उपजीव्य उपजीवकभावसम्बन्धः। गुरु अनुग्रहात् गुरु अनुग्रहाय यत्किञ्चित् उक्तं दोषाः क्षम्यताम् इति क्षमापूर्वकं विरमामि। धन्यवादः।